वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुं। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। सर्वेभ्यः स्वागतं, सर्वेभ्यः अभिनन्दनानि च। अस्मिन् पुण्ये शैक्षिके सांस्कृतिके च कार्यक्रमे उपस्थितेभ्यः सर्वेभ्योऽपि हृदयेनाहं स्वागतं प्रकटयामि। विशिष्य प्राध्यापकः पेन्न मधुसूदन महाभागः सप्ताह दीक्षाम् एतां निर्वर्तयिष्यति इति सुवर्णस्य सौगन्ध्यलाभः। पेन्ना महोदयः अतीव रुचिरवक्ता वर्तते, विद्वान् अस्ति, कथा च श्रीमद्भागवत कथा। अतः सर्वम् अत्र आनुरूप्यं पारस्परिकं बहु वर्तते। अतः वयं भगवतः कथामिमाम् आगामि दिवसेषु श्रुत्वा आत्मनः कृतार्थान् करिष्यामः। संस्कृत भारती बहुविधान् कार्यक्रमान् करोति। संस्कृत विषये जनजागरणं कर्तुं किञ्चिदिव संस्कृत यथाशक्ति संस्कृताध्ययने अध्यापने भाषणे च प्रवर्तयितुं संस्कृत भाषण रूप वातावरण निर्माणार्थं संस्कृत द्वारा संस्कृतेः परिपोषणार्थं च बहवो दशाब्दा गताः संस्कृत भारत्याः। तत्र बहुवारमयं प्रश्नः आगतः, मध्ये मध्ये बहुवारम् आङ्ग्लभाषापदेन सर्वे इति कथयन्ति। अद्यत्वे यत्किञ्चित् उत्तम गंभीर कार्यक्रमस्य सर्वे एकं निदानं भवति। सर्वे नाम जनगणना रूपं, नाम जनमत स्वीकरणं, नाम स्वीकृत विषये बिन्दुभूत विषये जनानां मनसि किं वर्तते तद् अवगम्य तदूर्ध्वं कथम् अस्माभिः कार्यक्रम आयोजनं करणीयम् इत्यादि वयं विचारयामः इति उत्तममार्गः एषः। सर्वैरेव अनुष्ठीयते। संसारे सर्वत्र एषा व्यवस्था वर्तते। एवं संस्कृतभारत्यापि बहुवारं प्रश्नोत्तररूपेण जनानां मनः अवगन्तुं कृतेषु प्रयत्नेषु स्मरामि, किमर्थं संस्कृतं पठितुमिच्छति इति एकः प्रश्नः बहुवारं संस्कृतभारती द्वारा स्वसंपर्के आगतानां जनानां कृते दत्तो वर्तते। तत्र मन्ये अधिकारिणः मया सह संवदेयुः। 180% जनाः श्रीमद् रामायणं पठितुम् अवगन्तुं, श्रीमद् भागवतं पठितुम् अवगन्तुं, श्रीमन् महाभारतं पठितुम् अवगन्तुम् इत्येव लिखन्तः आसन्। इदानीमपि लिखन्ति, पूर्वमपि अलिखन्, लेखिष्यन्त्यपि। तथापि संस्कृतभारत्याः प्रयासः आसीत्, यतो हि संस्कृतभाषा धर्मग्रन्थैः सांस्कृतिकग्रन्थैस्तु पूर्णरूपेण सम्बद्धा वर्तते इति तु जगति रूढाभिप्रायो वर्तते। अतः तदेतद्विना किञ्चित् लौकिकरूपमपि संस्कृतस्य प्रचारप्रसारार्थं समर्पणीयं वर्तते इति महानेव प्रयासः कृतः, क्रियमाणश्च वर्तते। सोऽपि प्रशंसनीयः प्रयासः, परन्तु अस्माभिरविस्मरणीयं यत् अन्ततो गत्वा मनसः
प्रसादजनकः आत्मनः उद्धारकः यः विशेषः संस्कृत भाषायां मात्रं वर्तते, संस्कृतेतर भाषासु नास्त्येव प्रपंचे, अस्ति चेदपि संस्कृतानुवाद रूपेण वर्तते इत्यतः संस्कृत भाषायाः अनितर सुदृढ़ वैशिष्ट्यमेव इमे ग्रन्था भवन्ति। श्रीमद् रामायणं, श्रीमद् भागवतं, श्रीमद् महाभारतम् अपि च विस्तृतवाङ्मयं वर्तते। उद्घाटक रूपेण मया न बहु वक्तव्यं, विद्वांसः सन्ति, सर्वे जानन्ति। अतः असौ प्रयासः अत्यंत प्रशंसनीयः, प्रशंसार्हश्च वर्तते। शुभारम्भः एषः श्राद्धपक्षस्य। पितृदिवसेषु भागवत कथा श्रवणेन पितरोऽपि उत्तमां गतिं प्राप्नुवन्ति इति शास्त्रं कथयति। श्राद्धादि सन्दर्भेषु भागवतादीनां पारायणादिकं गृहेषु प्रवर्त्यते। विशिष्य च पुण्या एषा भूमिः, महाराष्ट्रभूमिः, यत्र खलु परमभागवताः न एकः न द्वौ न त्रयः न दश न विंशतिः इति अगणन गणनाम् अतिक्रम्य भगवद्भक्तानां भूमिः महाराष्ट्रभूमिर्वर्तते। समग्र भारते एकत्र भगवद्भक्तानां समवायः वर्तते क्वचित् प्रदेशे इत्युक्ते तत्र प्राथम्यं महाराष्ट्रस्यैव वर्तते। तादृश भागवत भूमौ श्रीमद्भागवतस्य प्रवचनात्मक प्रयासकरणं संस्कृतभारत्याः अत्यन्तं प्रशंसार्हं वस्तु वर्तते। सप्ताहक्रमः यतोहि परीक्षन् महाराजः श्रीमद्भागवतं समग्रमपि शुकमहर्षि सकाशात् 7 दिवसेषु गृहीतवान् इत्यतः तदारभ्य भागवतस्य सप्ताह कार्यक्रमः, सप्ताहः इति प्रथा वर्तते। एकः सप्ताहः नास्ति चेत् सप्ताहः 100 भवितुमर्हति, परन्तु गणनं तु सप्ताहक्रमेण वयं कुर्मः इति परम्परा अपि तदारभ्य अद्यपर्यन्तं भागवत विषये भागवत प्रवचनं कुत्रापि प्रवर्तते तत्र सप्ताहक्रमेणैव प्रवर्तते। कुतः प्रथमं प्रवृत्तं भागवत श्रवणं सप्ताहात्मकम् आसीत्, अतः सप्ताहात्मकं श्रवणं, सप्ताहात्मकं पारायणं, सप्ताहात्मकं व्याख्यानम् इति एका सुदृढ परंपरा भारते बहु सहस्रेभ्यो वर्षेभ्यो रूढा वर्तते। अतः तामपि अनुवर्तयन्ति महानेशः सु अवसरः। भागवत विषये अहं वक्तुमपि असमर्थः, यतोहि विद्यावतां भागवते परीक्षा इति कथयन्ति। ये खलु सर्वविद्यासु पारीणा भवन्ति ते एव भागवतम् अध्येतुं स्प्रष्टुं विचारयितुमपि प्रभवन्ति। तेषामपि गमनं तत्र सरलं न भवति। पदे पदे तैः जागरूकैर्भाव्यं भागवत गमनसमये। कदाचित् इतरशास्त्रेषु तादृशी जागरूकता नापेक्ष्यते यावदपेक्ष्यते श्रीमद्भागवते। यतोहि एवमेव विदुषाम् एषः अभिप्रायः यत् विद्यावतां भागवते परीक्षा इति। एकतः एतादृशं गाम्भीर्यं भागवतस्य रूपम्, अन्यतः भागवतस्य रूपम् अतीव सरलं। सामान्य लघु पंचवर्षीय बालकस्यापि आह्लादकं वस्तु अपि तत्र वर्तते। इत्युक्ते अत्यंत पामरस्तरात् अत्यंत पंडितस्तरपर्यन्तम् उपादेयः कश्चन ग्रन्थो वर्तते इत्युक्ते तत् श्रीमद्भागवतमेव। यत्र खलु भगवतः श्रीकृष्णस्य लीलाः अत्यंत रुचिरया रीत्या उपवर्णिताः सन्ति। श्रवणमात्रेण बालानां किं मोक्षकामिनां शुकादि परब्रह्म परमात्मा शुकादि महर्षीणामपि आनंदे डोलायमानता भवति। तादृश भगवद्भक्ति लीला कथाः तत्र सरलया रीत्या अपि प्रतिपादिताः सन्ति। तेषां श्रवणेन यथा योग्यं
भागवत अमृतात् सर्वे जनाः लघुबालकमारभ्य प्रौढ़ विदुषां पर्यन्तं यथाशक्ति यथायोग्यं किंचित् अमृतम् उपादातुं तत्र भाण्डे अपेक्षितम् अमृतं वर्तते। अतः अत्र कदाचित् श्रोतृषु बहुविधा एव भवितुमर्हन्ति। केचन वैज्ञानिनो भवन्ति चेत् विज्ञानात्मक विचारमपि कुर्वन्तु। भगवतः 21 अवताराणां कथा अत्र वर्तते। भगवत् शब्दस्यैव भक्ति ज्ञान वैराग्य त्रयाणामपि जनकं भागवतम् इति कथयन्ति। भागवत इत्यत्र अक्षरचतुष्टयं वर्तते। तत्र विद्वांसः एवं विचारयन्ति। केचन ग्रन्थाः सन्ति, यथा इदानीं मोहमुद्गरस्तोत्रः आलपितो वर्तते तत्र भवत्या भगिन्या। तादृश स्तोत्रेषु तु ज्ञानपरम्परा वर्तते, क्वचित् तत्र वैराग्यपरम्परा अपि वर्तते, एवमेव भक्तिपरम्परा अपि आवश्यकी। एषा त्रिवेणी भवति। भक्ति ज्ञान वैराग्य इति वेणीत्रयं मिलित्वा त्रिवेणी भवति। तस्यां त्रिवेण्यां निमज्जनेनैव वयं कृतार्था भवामः। अत्र वेणीत्रयमपि समानं प्रधानं वर्तते। ज्ञानमपि प्रधानं, वैराग्यमपि प्रधानं, तेन सह भक्तिरपि प्रधाना वर्तते। बहु वक्तव्यं। भागवते न आदिर्वर्तते न अन्तो वर्तते। अत्यन्त रमणीयः ग्रन्थः। अपि च शैल्या अपि रामायण एतु मधुसूदन महाभागः जानाति। रामायणादिषु शैली विभिन्ना वर्तते, महाभारते शैली विलक्षणा वर्तते। श्रीमद्भागवते व्यासमहर्षिः आत्मानं विस्मृत्य वस्तुतः लिखितवान् वा नो चेत् एवम् उद्गमः यथा वेदानाम् आविर्भावः आसीत् तथा व्यासभगवतः मुखारविन्दात् कदाचित् एतत् उद्गतं वर्तते इति मन्ये। अतीव रमणीयता तत्र साहित्यपरतया अपि बहु वर्तते। अतः यावत् यः अनुभवितुं शक्नोति, यावद्दूरं पारञ्च यः गन्तुं प्रभवति, तावद्दूरं वस्तु प्रदातुं केवलम् एकमात्रग्रन्थः भागवतग्रन्थो वर्तते। अतः भवन्तः सर्वे कृतार्थाः सन्ति। अद्यारभ्य कतिपय दिनपर्यन्तं भागवत कथानां विचार विस्तृत विश्लेषणम् अत्र कन्ना महोदयः करिष्यति। तत् श्रुत्वा सर्वे वयं कृतार्थाः भवेम। एकमन्यत् किञ्चित् वक्तव्यं। संस्कृत भारती द्वारा अति लघु प्रयत्न द्वारा ऐदं प्राथम्येन जीवने मुखमुद्घाट्य सदोषं वा अदोषं वा किंचित् एकं वाक्यं वाक्यद्वयं वाक्यत्रयं यथा बालकः चलितुमारब्धवान् एकं पदं गच्छति पतति, द्वितीयं पदं गच्छति पतति, तृतीयं पदं गच्छति भ्रमति, अनन्तरं पुनः कतिचन पदानि गच्छति, पुनरपि सैव अवस्था इति क्रमेण यथा गमनादिकं शिक्षते तद्वत् भाषा विषये एकैकवाक्यतः अभ्यासं कृत्वा कृत्वा बहुदूरं संस्कृते निर्दुष्टं वक्तुं, आलपितुं, संवादं कर्तुं, स्वमनोगतं प्रकटयितुं शक्नुवन्तः सन्ति न सहस्रशः अपि तु लक्षशो जनाः। एषः कश्चन गम्भीरः अतीव मनसः आनन्ददायको विषयः। अनौपचारिकरूपतया एव संस्कृतादिविद्यानाम् आगामि काले उद्धारो वर्तते। औपचारिकविद्यासु केचन वैदुष्यार्थम् अध्ययनादिकं कुर्युः, परन्तु अनौपचारिकरीत्या एव वयं समाजे संस्कृतं नेतुं प्रभवामः इत्यत्र संशयो नास्ति। तेन कारणेन तेन क्रमेण ये संस्कृते किञ्चित् दीक्षिताः, संस्कृतभाषणे प्रवेशिताः, संस्कृतभाषणे दीक्षिताः, संस्कृतभाषणे अवतारिताः ये वर्तन्ते, स्वस्वप्रागल्भ्यानुसारं केचन प्रथमस्तरे भवेयुः, केचन मध्यमस्तरे भवेयुः, केचन
उत्तमस्तरे भवेयुः बहुविधस्तराः वर्तन्ते तेषां सर्वेषामपि अत्यन्त अपेक्षितम् एकम् आवश्यकं वर्तते यः कुतः संस्कृतभाषया वयं वक्तुं काठिन्यं वा भ्रमप्रमादादिकं वा कुर्मः कुतः मातृभाषायां न कुर्मः अनायासेन कथं मातृभाषायां वदामः किमर्थं किञ्चित् संस्कृतभाषणे आयासम् अनुभवामः इति विचारयामश्चेत् तत्र कारणं केवलं श्रवण संस्कार अभावः भाषायाः श्रवणं यावदधिकं भवति या कापि भाषा भवतु श्रवणं निरन्तरं श्रोत्र संयोगः भाषायाः भवति चेत् प्रथमदिने किमपि न ज्ञायते ध्वनिमात्रं ज्ञायते क्रमशः शब्दाभिज्ञानं भवति अर्थज्ञानं न भवति किञ्चित् किञ्चित् अनन्तरं ऊहात्मक अर्थज्ञानं भवति अनन्तरं तदर्थज्ञानं परिष्कृतं जायमानं सत् भाषायां प्रावीण्यम् आयाति अतः लघुबालकः गृहे जातः कतिपयवर्षैः स्वमातृभाषया सम्यक् भाषते व्यवहरति इत्युक्ते तस्य नैरन्तर्येण शब्दश्रवणमेव तत्र कारणं वर्तते तादृश श्रवण संस्कारः इति वयं संस्कृतभारत्यां भूयो भूयः कथयामः अतः एतादृश कार्यक्रमाणां द्वारा विस्तृतरूपेण अद्य सौभाग्यवशात् कस्यापि कुत्रचित् गमनं नास्ति स्वस्वगृहे सुखेनोपवेष्टुं शक्नुवन्ति संपर्कस्तु अतीव सरलो जातः साक्षात् संपर्को जातः अग्रे एव वर्तते इव भावयामः अनुभवामः यद्यपि मध्ये सहस्रशः किलोमीटर्स् दूरं वर्तते अतः एतादृश श्रवण संस्कारः भवति श्रवण संस्कारः अन्येन केनचित् शुष्केन निष्प्रयोजनेन निरर्थकेनापि किमर्थं करणीयम् यत् चतुर्विध पुरुषार्थानामपि प्रदाता भगवान् यो वासुदेवः वर्तते तस्यैव श्रवण कीर्तन द्वारा अपि श्रवण संस्कारो भवति सुवर्णस्य सौगन्ध्यमागतम् इति कृत्वा अयम् उपक्रमः यदा शिरीष महाभागः मम सकाशे आगतः महान् मनसि आनन्दः अभवत् यद्यपि अहं भागवत विषये अधिकं न जानामि बहु पठिता अपि नास्मि श्रीमद्भागवतस्य तथापि कतिपय वचनान्येव आदौ वक्तव्यानि इति ओमित्युक्तवान् अस्मि अहं भगवन्तं प्रार्थये संकल्पित एष कार्यक्रमः अत्यन्त यशस्वितया परिपूर्यतां न एकवारम् एष भवतु नैरन्तर्य कार्यक्रमः यथा योग्यं जनाः अन्वयं कुर्वन्ति यथा योग्यं च बहिर्भवन्ति यतोहि संसारः सर्वेषां स्वस्व व्यापाराः वर्तन्ते सर्वे निर्वहणीयाः भवन्ति अतः एतादृश श्रवण संस्कार आधायक उत्तम सांस्कृतिक आध्यात्मिक धार्मिक ग्रन्थानां सरल संस्कृत माध्यमेन व्याख्यानादि रूपः यः एष कार्यक्रमः पुण्यभूमौ महाराष्ट्रेषु प्रथमवारम् आरब्धः प्रथमवारमपि श्रीमद्भागवतं सर्वपुराणानां ग्रथनानन्तरं तत्र धर्मान् लोकं राजनीतिं संस्कृतिं जीवनं जीवनेतरं सृष्टिं प्रलयं वंशं वंशानुचरितं सर्वमुक्त्वा श्रान्तो भूत्वा भगवान् वेदव्यासः आत्मनः केवलं सन्तोषाय कुत्रापि तृप्तिमलभमानः श्रीमन्महाभारतेऽपि तृप्तिमलभमानः अष्टादश पुराणग्रथनेनापि सन्तोषञ्च मनश्शान्तिञ्च स्वसन्तोषम् अलभमानः श्रीमद्भागवतं व्यरचयदिति स्वयमुपोद्घाते वर्तते अतः श्रीमद्भागवतग्रन्थः सामान्यो नास्ति अतः तादृश तुष्टिः तादृश सन्तोषः तादृश आत्मानन्दः अस्माकमपि सर्वेषाम् आवश्यकं वर्तते स्वस्वक्षेत्रे प्रवर्तमानानाम् अतः सर्वेषाम् एतेन शुभेन उपक्रमेण शुभं भूयात् कार्यक्रमः अतीव यशस्वी सम्पद्यताम् एवं पेन्ना महोदयः अतीव विद्वान् अस्ति प्रौढविद्वान् अस्ति न्यायादिशास्त्रेषु कृत गंभीर परिश्रमो वर्तते वेदांत विज्ञानवान् वर्तते
अतः अत्यंत योग्य गुरुमुखात् यथा भागवत श्रवणं सर्वेषां भवतां प्रतिदिन श्रेयसे जीवनस्य श्रेयसे कल्पताम् इति भगवन्तं वासुदेवं सम्प्रार्थ्य विरमामि। धन्यवादः। धन्यवादाः महोदय। सर्वेषां सुप्रभातं व्याहरामि। नारायणः परं ब्रह्म सर्वकारणकारणं प्रपद्ये वेङ्कटेशाख्यं तदेव कवचं मम। श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादशङ्करं लोकशङ्करम्। अस्मद्गुरुभ्यो नमः। श्रीमन्नारायणाय नमः। श्री सच्चिदानन्द घनस्वरूपिणे कृष्णाय चानन्त सुखाभिवर्षिणे विश्वोद्भवस्थान निरोध हेतवे नुमो वयं भक्तिरसाप्तये अनिशम्। कृष्णं वन्दे जगद्गुरुम्। वयं संस्कृत भारती द्वारा आयोजिते अस्मिन् पुण्य कार्यक्रमे स्मः। विशिष्य अद्य एतस्य शुभारम्भं कर्तुं स्वयम् उपस्थिताः परमश्रद्धेयाः गुरुवर्याः कुटुम्बशास्त्रिणः एतस्य शोभां वर्धयन्तः आसन्। अहं पश्यामि अत्र भवन्तः वैदिकाः वेदान्तिनश्च एतादृशानाम् आशीर्वादान् प्राप्य अस्माकं कार्यक्रमः अवश्यमेव सफलताम् एष्यति इति मम महान् विश्वासः। अतः सर्वथापि स्थाने अयं समागमः इति पश्यामि। भागवतमिति कारणेनैव कश्चन मोहो जातः। सामर्थ्ये असत्यपि तत्र प्रवृत्तिः केवलं भगवत् कथाश्रवण कौतूहलं कौतुकं तत्रैव मनसः निवृत्तिः इति कारणेन एतत् स्वीकृतम्। अन्यथा तु सन्ति समर्थाः बहवः। तेषु सत्स्वपि मयि एतत् कार्यं न्यस्तम् इत्यत्र संस्कृतभारत्याः प्रमुखाः श्रीश देवपूजारी महोदयाः, श्रीश बेडस्गांवकर महोदयाः, वैखरी कुलकर्णी महोदया एते सर्वेपि महान्तः मयि विश्वस्य एतन्मुखादेव किञ्चित् भागवत कथा श्राव्यतामिति मामत्र आदिष्टवन्तः। अतः सर्वथा अहं मम जन्मनः सार्थकतां पश्यामि। यतः भगवतः स्मरणम् इति महते पुण्याय तदपेक्षया भगवतः नामकीर्तनं, भगवतः वृत्तकीर्तनं, भगवतः कर्म संकीर्तनम् इति सर्वमपि न केवलम् आनन्दाय महते पुण्याय च भवति, निःश्रेयस हेतुश्च भवति इति वयं सर्वे जानीमः। अतः तत्र मम कश्चन मोहः उत्पन्नः यत् ऐदं प्राथम्येन आयोजिते अस्मिन् कार्यक्रमे मामेवम् आदिष्टवन्तः, अतः अयमेव भगवतः आदेशः इति मत्वा अहम् आत्मानमत्र प्रवर्तयन्नस्मि, न तु स्वशक्तिगर्वेण इति पूर्वमेव निवेदयितुम् इच्छामि। यत्र भगवान् साक्षात् प्रमाणं तत्र कर्ता कारयिता च भगवान् इति कारणेन मादृशानां मुखादपि स्वमाहात्म्यं गाययितुं यदि भगवान् इच्छति तर्हि अवश्यमेव तत् सफलं भविष्यति इति मम सुदृढः विश्वासः। अयि सुहृदः, भागवती कथा भवत्यत्र बहु वक्तव्यं। यथा आचार्यैः पूर्वमेव उक्तं, भागवतस्य आरम्भः कथं जातः इत्यादि सर्वं सुष्ठु निरूपितं, सुमधुरया रीत्या प्रतिपादितं। संस्कृत भारती द्वारा संस्कृत भाषा प्रचारो भवतु, भागवत प्रचारो भवतु, अस्माकं भारतीय संस्कृतेः प्रतिष्ठा भवतु, सर्वेपि भारतीयाः इतरे च अस्माकं संस्कृतेः औन्नत्यं जानीयुः इति दृष्ट्या केचन कार्यक्रमाः काले काले आयोज्यन्ते।
तेषु कार्यक्रमेषु बहवः सहभागिनो भूत्वा संस्कृतक्षेत्रस्य भारतभूमेः तथा संस्कृतेश्च माहात्म्यं जानन्ति। अनया रीत्या भारतं भविष्यति इति। एतद्दृष्ट्या एव बहवः कार्यक्रमाः आयोज्यन्ते। अत्र अहमेकम् उदन्तं स्मरामि यत् सार्धैकवर्षात् वर्षद्वयात् प्राक् कविकुलगुरु कालिदास संस्कृत विश्वविद्यालयस्य भारतीय दर्शन विभागद्वारा भागवत कार्यक्रमः कश्चन आयोजितः आसीत्। तदा मराठी भाषया 10 दिनानि यावत् मया भागवत प्रवचनं कृतम्। अनिशं मम भागवत पारायणं भवत्येव प्रचलति। अहं प्रतिदिनं भागवत पारायणं करोमि। इतः पूर्वं रामायणादि पारायणं जातं, परन्तु इदानीं नियतरूपेण भागवत पारायणं प्रचलति। अतः भगवान् एवं चिन्तितवान् स्यात् यत् अयं भागवतं पठति, इदानीं किञ्चित् तद्विषये जनान् वदतु इत्यपि चिन्तितवान् स्यात्। अतः वर्षद्वयात् प्राक् कश्चन कार्यक्रमः कृतः। अन्तिमे दिने अस्माकं सर्वेषाम् आश्चर्यकारणं नाम तिरुपतितः प्रसादः स्वयं प्राप्तः। लड्डू इति प्रसादः। सर्वेषाम् आश्चर्यं जातं। तदा मयोक्तं भगवान् प्रसन्नः इत्यस्य निदर्शनम् एतत् यत् अन्तिमदिने अचिन्तितरूपेण प्रसादः स्वयं प्राप्तः। अस्माभिस्तावत् अन्नप्रसादः स्थापितः, परन्तु लड्डू प्रसादः, मोदक प्रसादः सर्वान् मोदयितुं स्वयमेव प्राप्तः इति भगवतः प्रसाद निदर्शनं वयं चिन्तितवन्तः। तथा मम अत्र दीक्षा जाता। भागवत कथा भवतु इति एकः आदेशश्च प्राप्तः। अस्माकं पूर्वजेषु प्रपितामहाः बहुधा भागवत पारायणादिकं कृतवन्तः। तथा सजीव समाधिं स्वीकृतवन्तः। महबूब नगर कोटकदिर प्रदेशे सजीव समाधिं स्वीकृतवन्तः। इदानीमपि तेषाम् उत्सवः प्रचलिष्यति। तादृशानां पूर्वजानां पुण्यलेशेनैव मम एतादृश कार्येषु प्रवृत्तिर्भवति इति अहं पश्यामि। इदं भागवतं पिबत भागवतं रसमालयम् इति स्वयं भागवतारम्भे कथितं भगवता वेदव्यासेन। भगवान् वेदव्यास इति अस्माकमेव न सम्पूर्णस्य जगतः गुरुः। भगवान् वेदव्यासः जगद्गुरुः। यतः भगवान् वेदव्यासः यावत् जानाति, यथा जानाति तत् चिन्तयितुमपि अशक्यं। यतः अहमेवं पश्यामि, भारतस्य सर्वविध स्वरूपं, भौगोलिकं स्वरूपं, धार्मिकं स्वरूपं, आध्यात्मिकं स्वरूपं, वैज्ञानिकं स्वरूपं, भाषिकं स्वरूपं, सर्वविध स्वरूपं जानानः कश्चन एकः विश्वकोशवत् तिष्ठति भगवान् वेदव्यासः। अतः इदं भारतवर्षम्, अयमस्माकं देशः इति गर्वं वोढुम् अस्माकं पुरस्तात् विद्यते भगवान् वेदव्यासः, यः सम्पूर्णं भारतवर्षम् एकीकृत्य इदानीं पर्यन्तमपि रक्षितवान्। इतः परमपि भगवतो वेदव्यासस्य वाङ्मयकारणेनैव भारतवर्षं सुदृढम् एकरूपं तिष्ठति, स्थास्यति इति अस्माकं सर्वेषामपि विश्वासः। तादृशस्य वेदव्यासस्य हृदयारविन्दात् ततश्च मुखारविन्दात् निःसृतमिदम् अमृतम् साक्षात् शुकमुनिना प्राप्तं, ततश्च परीक्षित व्याजेन सर्वेषां पुरः प्रकटितम् एतादृशं भागवतामृतम्। भगवान् वेदव्यासः साक्षात् श्रीमन्नारायणावतारः इति वयं जानीमः। तादृशः भगवान् वेदव्यासः पुराणवाङ्मयं सृष्ट्वा महाभारतसंहितामपि निष्पाद्य आविष्कृत्य ततश्च निर्वृतिम् अलभमानः बहुधा चिन्ताक्रान्तः आसीदिति।
तदा नारद महर्षिः तं प्राप्य चिन्ताकारणं पृष्टवान्। तदा भगवता वेदव्यासेन किमुक्तम्? अहं सर्वमपि कृतवान्, अहं सर्ग प्रतिसर्ग वंश मन्वन्तर कथादिकमपि वर्णितवान्, तथापि मम मनः किमर्थं न प्रसन्नं, किमपि हीयते इव, किमपि न्यूनमिव, हृदयं शून्यमिव किमर्थं भाति मे इति तदुत्तरम् अपराप्नुवन् अहम् अत्र स्थितः इत्युक्तं सरस्वती इति। पश्यन्तु, एतादृशमेव घटितं काव्यकण्ठ गणपतिमुनीनां जीवने। गणपतिमुनयः इति काव्यकण्ठाः जन्मनः 10मे वर्षे गणपतिमुनिः काव्यं लिखितं। पाण्डव धार्तराष्ट्र समागमः इति किञ्चन काव्यं कृतं 10मे वर्षे। तदनन्तरं ज्योतिषादि शास्त्राणि अधीतानि। आशु कवयः एकघण्टात्मककाले एव 500 श्लोकान् कर्तुं समर्थाः तादृशाः गणपतिमुनयः आन्ध्रदेशीयाः। ते योगिनः, वैदिकाः, मन्त्रविदः, ज्योतिषिकाः तादृशाः। इतोपि माहात्म्यं नाम ते रमणमहर्षि सकाशं गत्वा रमणमहर्षेः महत्त्वं ज्ञात्वा प्रथमवारं ते उक्तवन्तः, वेङ्कटरमण इति अयं भगवान् रमणः, रमणमहर्षिः इति नामकरणं कृतवन्तः गणपतिमुनयः। तदा रमणमहर्षयः स्वयम् उक्तवन्तः, अयं मम तातः पिता, अतः नायन इति तेलुगु भाषया उक्तवन्तः। एतादृशः घनीयान् कश्चन सम्बन्धः द्वयोरासीत्। तादृशः सर्वशास्त्रवित् मन्त्रवित् यः जीवने कपालसिद्धिं प्राप्तवान्, आशु कवित्वं प्राप्तवान्, भुवनेश्वरी कृपा प्रसादं प्राप्तवान्, परशुराम दर्शनं प्राप्तवान् महेन्द्रगिरौ, तादृशः महान् कश्चन विभूति विशेषः काव्यकण्ठ गणपति मुनिः अन्ते एकं पत्रं लिखितवान् रमण महर्षिं प्रति। पत्रे एवं स्व मनसः क्षोभं वर्णितवान्, यत् सर्वमपि मया कृतं, सर्वविध योगाः अभ्यस्ताः, योगसिद्धिः अनुभूतवान्, तथापि मम मनसः निर्वृतिः नास्ति, मम मनसः आनन्दः नास्ति इति। तदा रमण महर्षिणा कश्चन उपदेशः प्रदत्तः इति। एवं वयं पश्यामः, भगवान् वेदव्यासश्च एवं मनसः तृप्तिम् अप्राप्य तत्र चिन्ताक्रान्तः आसीत्। तदा नारद महर्षिः तं प्राप्य यदुक्तवान् तद् भागवतस्य आरम्भे वर्तते, प्रथमस्कन्धे। वयं तदपि द्रक्ष्यामः। एवं नारद महर्षेः उपदेशेन भगवान् वेदव्यासः प्रेरणां प्राप्य भागवत संहितां चकार इति। तदा कश्चन सन्देहोऽपि भवति, यदि सर्वविध वैराग्यं प्राप्तवान् वेदव्यास महर्षिः, किमर्थं वा पुनश्च भगवति वा रक्तिः इति। परन्तु अत्र अयमेव विशेषः भागवत संप्रदाये, भागवत ग्रन्थे च, यत् भवन्ति आत्मारामाश्च मुनयः निर्ग्रन्थापि उरुक्रमे एतादृश भक्तिं कुर्वन्ति, अहैतुकीं भक्तिं कुर्वन्ति अधोक्षजे इति वयं पश्यामः। आत्मारामाश्च मुनयः निर्ग्रन्थापि उरुक्रमे कुर्वन्ति अहेतुकीं भक्तिं। किमर्थम्? इत्थंभूतगुणो हरिः, हरिः इत्थंभूतगुणः। तर्हि तादृशस्य भगवतः परमेश्वरस्य सकलजगत् पालकस्य गुणसमुदायस्य ज्ञानं, स्मरणं, कीर्तनं, परस्परबोधनम्
इति महते पुण्याय भवति। अतः अहं सर्वथा अभिनन्दामि अस्माकं ज्येष्ठान् संस्कृतभारतीतः एतादृश कार्यक्रमस्य आयोजने। यतः एतादृशः कार्यक्रमः अवश्यमेव अस्माकं जीवनस्य सार्थकतां प्रकटयिष्यति कालान्तरे। सद्यः हृदि अवरुध्यते इति भागवतस्य आद्य श्लोकेषु वर्तते। यः भगवतः गुणान् शृणोति तस्मिन्नेव क्षणे भगवान् तस्य भक्तस्य हृदि अवरुध्यते इति। परन्तु शुश्रूषिभिः तत्क्षणात् इत्युच्यते खलु, तदेव मनसि कृत्वा वयं प्रवर्तामहे। एतादृशं भागवतम्, एतस्य माहात्म्यं पाद्मपुराणे, स्कान्दपुराणे, अन्यत्र च जेगीतम्, अर्थात् बहुधा गीतम्। भागवतस्य माहात्म्यं कीदृशम् इति पदे पदे पुराणेषु बहुधा कीर्तितम्। एतादृशं भागवतम् पाद्मपुराणे विशिष्य कथा माध्यमेन एतस्य माहात्म्यं कथितं। तर्हि इदानीम् अस्माकं संशयो भवति। यदा किञ्चित् ज्ञायते तदा संशयो भवति। यतः क्लिश्यत्यन्तरितो जनः इति भागवते एव कुत्रचित् भवति। द्वावेव सुखमेध्येते क्लिश्यति अन्तरितो जनः इति। अर्थात् यः पण्डितः, अस्माकं शास्त्रीपादानामिव यः पण्डितः सः अज्ञानम् अतिक्रान्तः। यश्च अज्ञानी वर्तते सः अत्र न पश्यति, परन्तु यः मध्ये तिष्ठति सः क्लिश्यति इति। किमर्थं? किञ्चित् जानाति किञ्चित् न जानाति इति क्लेशः। अतः संशयो भवति। भागवतं किं? भगवतः इदं भागवतम्, भागवतस्य इदं भागवतम्। अत्र भागवत ग्रन्थे 18,000 श्लोकात्मक संहिता ग्रन्थः। अतः 18 साहस्री संहिता। यथा 80 साहस्री इति वयं वदामः, तथा 18 साहस्री एषा संहिता। अत्र वस्तुतः पुराण संदोहः 4,00,000 श्लोकात्मकः। तत्र 18,000 श्लोकाः अत्र विद्यन्ते। अत्र 12 स्कन्धाः सन्ति। विशिष्य 35,300 अध्यायाश्च सन्ति। एवं स्थूलं शरीरं भागवत ग्रन्थस्य बहिरूपम् इति वयं पश्यामः। भागवतम् इति भगवतः इदं, भगवतः चरित्रं, भगवतः अवतारचरित्रं, भगवतः कर्मचरित्रं, भगवतः गुणवैभववर्णनम् इति एकपार्श्वतः। अतः भगवतः इदं भागवतम्। परन्तु मध्ये ये केचन भागवताः सन्ति तेषामपि चरितं, यथा ऋषभदेवस्य, यथा रन्तिदेवस्य, यथा अम्बरीषस्य, ध्रुवस्य, प्रह्लादस्य, वृत्रासुरस्य। वृत्रासुरः महाभागवतः। तादृशानां बहूनां भागवतानाम्, अर्थात् ये भगवति आत्मानं न्यस्य जीवन्ति ते भागवताः, तेषां महाभागवतानामपि चरितमस्ति। अतः उभयथापि भागवतं, भगवतः भागवतानाञ्च चरितम्। अत्र प्रश्नः, भगवान् कः? किमर्थं तस्य चरित्रम् अस्माभिः पठनीयम् इति। अत्र भगवान् इति शब्दः कथं व्युत्पन्नः इत्युक्ते, भगः अस्य अस्ति इति भगवान्, गुणवान् धनवान् इव भगवान्। संस्कृते भग इति ऐश्वर्यवाचक शब्दः। ऐश्वर्यम् इत्युक्ते ईश्वरस्य इदम् ऐश्वर्यम्। पुनः प्रश्नः, ईश्वरः कः? एकैक प्रश्नद्वारा कस्यचन शब्दस्य गूढं स्वरूपम् अवगन्तुं शक्यते। अतः ईश्वरः कः
इत्युक्ते ईश इति धातोः निष्पन्नः ईश्वरशब्दः सर्वप्रभुतां दर्शयति, सर्वव्यापि, सर्वपालक, सर्वनियन्तृ शक्तिं बोधयति। अतः ईश इति शब्देन, ईश्वर इति शब्देन च एकं तादृशं तत्त्वं बोधयितुम् इष्यते यत् तत्त्वं जगत् सृजति, जगत् रक्षति, अवति, जगत् अत्ति इति वदन्ति, संहरति अर्थात् उपसंहरति, न तु भक्षयति। अत्ता चराचर ग्रहणात् इति ब्रह्मसूत्रमस्ति, तत्र वदति अत्ता अर्थात् भक्षकः। भक्षकः इति उभयविध भक्षणं भवति। भक्षकः इति सोदरपूर्तिः अपि करोति। अत्र तु ईश्वरः इति यत् तत्त्वं वर्तते तत् सर्वं सृजति, सर्वं पालयति, सर्वं उपसंहरति, पुनः स्रष्टुमेव। एवं तर्हि ज्ञानेश्वर महाराजाः ज्ञानेश्वर्याः 11तमे अध्याये पृच्छन्ति, यदा विश्वरूपदर्शनं भवति तदा श्रीकृष्णस्य पुरस्तात् स्थित्वा अर्जुनः वदति, अहमेव पृष्टवान् विश्वरूपदर्शनं करोतु, अहं विश्वरूपं द्रष्टुमिच्छामि इति अहमेव उक्तवान्। परन्तु एतादृशं विश्वरूपं दृष्ट्वा इदानीं पुरा मम गाण्डीवं स्रंसते हस्तात् त्वक्चैव परिदह्यते इति या स्थितिर्जाता, वस्तुतः इदानीं ततोपि द्विगुणीकृता स्थितिरस्ति। यतः इदानीं मम शरीरे कम्पः भवति, वेपथुर्भवति, कम्पः, मम भयं भवति। एतद्वा तव रूपम् इति अर्जुनः पृच्छति। एतद् रूपं द्रष्टुम् अहम् आतुरताम् अनुभूतवान्, परन्तु एतद् रूपं सर्वं भवान् भक्षयतीव, उपसंहरतीव, सर्वसंहारक एव इति। तर्हि यदि सर्वसंहारः करणीयः किमर्थं सृष्टिः इति अर्जुनः पृच्छति इति ज्ञानेश्वर महाराजाः कथयन्ति तत्र। पश्यन्तु, उपसंहर्तृत्वम् इति वस्तुतः नेगेटिव् प्रतिकूलमिति न, एतत् सृष्टिः पुनश्च तादृशं यः सर्वं करोति। अत्र शैव संप्रदाये, काश्मीर शैव संप्रदाये इतोपि द्वयं, सृष्टि स्थिति संहार तिरोधान अनुग्रह इति पञ्चकृत्यानि। एतानि पञ्चकृत्यानि यः करोति, यः अनुग्रहं करोति, तिरोधानमपि करोति, पञ्चकृत्यानि यः करोति सः ईश्वरः, सः भगवान्। तर्हि इदानीं वयं भगशब्दस्य एतमर्थं जानीमश्चेत् भगवन्तं जानीमः। भगवन्तं जानीमश्चेत् भागवतं सम्यक् आस्वदितुं शक्नुमः। तावत्पर्यन्तं यदि भगवान् न ज्ञातः, सम्यक् भगवत् शब्दस्य अर्थः न ज्ञातः, तर्हि भागवतस्य तात्पर्यं न ज्ञायते। भागवतं किमर्थम् इति केचन पृच्छन्ति, केचन जिज्ञासया पृच्छन्ति, केचन अज्ञानेन पृच्छन्ति, केचन अहङ्कारेण पृच्छन्ति किमर्थम् इति। परन्तु तस्य उत्तरं भागवते एव दत्तं, यत्र एतावदेव जिज्ञास्यम्, एतावदेव जिज्ञास्यम्, किं तत् अन्वय व्यतिरेकाभ्यां यत् स्यात् सर्वत्र सर्वदा इति। एतद् जिज्ञास्यं किं किं ज्ञातव्यम् अस्माभिः जीवने, किमर्थं ज्ञातव्यं, प्रश्नद्वयं। तत्र एतावदेव जिज्ञास्यम् इति भगवता वेदव्यासेन अतिस्पष्टतया निर्दिष्टम्। किं तत्? यत् अन्वय व्यतिरेकाभ्यां सर्वत्र सर्वदा स्यात् तद् विजिज्ञास्यम्, तदेव विजिज्ञासितव्यम् इति। अन्वय व्यतिरेकाभ्यां ज्ञानेश्वर महाराजाः वदन्ति ज्ञानेश्वर्यां, दोणी डोळी पाहवे दोणी डोळे तद् अन्वय व्यतिरेक इति। अन्वयेन व्यतिरेकेण इति नेत्रद्वयेन अस्माभिः एक भगवत् तत्त्वं विश्वे दर्शनीयं, साक्षात्कारः करणीयः। एतदेव निःश्रेयसाय भवति, अर्थात् अस्माकं मनुष्यजन्मनः सार्थकतां सम्पादयति इति। अतः वदति एवं
भागवतं भगवतः इति भगवान् अयम् उत्पत्तिञ्च स्थितिञ्चापि उत्पत्तिं स्थितिं प्रलयं विद्याम् अविद्यां यः वेत्ति सः भगवान्। अतः भगवान् वेदव्यासः शंकर भगवत्पादाः किमर्थं यः संपूर्ण जगतः सृष्टिं स्थितिं संहारं ज्ञानम् अज्ञानं भूतानाम् आगतिं गतिं अर्थात् प्राणिनः कुत उद्भवन्ति कुत्र प्रलीयन्ते इति सर्वं यः जानाति सः वाच्यः भगवान् इति। अत्र किञ्चित् तत्त्वमस्ति भगवत् तत्त्वं तत् स्वतः प्रमाणं तस्य अनुभवं ये प्राप्तवन्तः सत्पुरुषाः यथा ज्ञानदेव महाराजाः शुक तत्पूर्वं शुक महर्षयः वेदव्यासः नारद शाण्डिल्य देवरात एवं असितः एवं एते सर्वेपि सत्पुरुषाः आळ्वार् नम्माळ्वार् पेरियाळ्वार् तिरुमंगै आळ्वार् तिरुमोशि आळ्वार् गोदादेवी एते सर्वेपि अस्माकं पुरस्तात् साक्षात् निदर्शनं यत् भगवत्तत्वम् अस्ति तद्धेतु व्यपदेशाच्च इति ब्रह्मसूत्रेण यद् दर्शितं सर्वेषाम् आनंद कारणमस्ति सर्वाणि भूतानि तस्यैव आनंद मात्राम् उपजीवन्ति इति वदन्ति। अतः अस्मासु आनन्दः यदा भवति तस्य आनन्दस्य मूलं किञ्चित् तत्त्वमस्ति तत् भगवत् तत्त्वं। नो चेत् वयं कुतः आनन्दं प्राप्नुमः कुतः आगताः कुत्र जीवामः कुत्र अस्माकं पुनश्च निकेतनम् अस्माकं कुत्र इति पश्चात् तत्र भवति भगवत् तत्त्वं तदेव एकं तत्त्वं तद् ज्ञातव्यम् इत्युक्ते कथं ज्ञातव्यं स्वानुभवेन ज्ञातव्यम् अस्मादृशानां तावत् स्वानुभवो न भवति अस्माकं कथम् अनुभवो भवेत् गुरूपदेशं विना यतः वयम् उत्तमाधिकारिणः न स्मः वयं मंदाधिकारिणः अतः अस्माकं तादृशी योग्यता नास्ति इति कारणेन गुरुः उपाश्रयणीयः सद्गुरुः गुरवः सर्वे सन्तयो भवन्ति सद्गुरुः तर्हि सत् पदार्थं गृह्णाति उपदिशति इति सः सद्गुरुर्भवति। गुरुरूपेण कश्चन अस्माकं जीवने स्वयं आगत्य अस्मान् उपदिशति भगवत्तत्त्वं तदा वयम् उपदेशेन भगवत्तत्त्वं जानीमः इति भागवतम् इति भगवत्तत्त्वस्य स्वरूप स्वभाव गुणादिवर्णनम्। तस्य भगवत्तत्त्वस्य स्वजीवने ये अनुभवं प्राप्तवन्तः तेषाम् अनुभवाः तेषां जीवनं तेषां तत्र सम्प्राप्तं फलम् इत्यादिकं सर्वमपि भागवतम्। अतः भागवतमिति कश्चन ग्रन्थः अल्पज्ञानां कृते भागवतमिति सम्पूर्णं विश्वम् उत्तमानां कृते विश्वमेव भागवतम्। अतः एतद् एकया ईश्वर बायोग्रफी यतः अत्र खलु भगवान् आत्मनः विषये कथयति आत्मनः विषये वर्णयति केन रूपेण तत्र स्वयमेव वेदव्यास महर्षि रूपेण कथयति। अतः वयं पश्यामः कस्मै कस्मै इति ब्रह्मणे यतः ब्रह्म तु निर्गुणं तत्र सगुणं तर्हि कस्मै येन विभासितोऽयम् अतुलो ज्ञानप्रदीपः पुरा तद्रूपेण च नारदाय मये कृष्णाय रूपिणा योगीन्द्राय तत् आत्मन्यतः विमलं तत्शुद्धमित्यपि विशोकममृतं सत्यं परं
धीमहि इति अन्ते अर्थात् द्वादशस्कन्धे कश्चन श्लोकः एवं यत् नारायणः उपदिष्टवान् ब्रह्मा तदनन्तरं व्यासः उपदिष्टवान् सः बोधितवान् सः महाराज बोधितवान् इति क्रमः खलु अनया रीत्या अनया रीत्या एतद् भागवतं भुवम् आगतम् अतएव रसिका भुवि भावुकः इति अत्र भुवि इति शब्दः सार्थः भुवि भावुकाः इत्यत्र स्वयमेव भुवं प्राप्तमिदम् अमृतम् अन्यथा तु स्वर्गे भवति अतः भवन्तः एतद् सम्यक् पिबन्तु पिबत भागवतं रसमालयम् इति खलु उक्तम् अस्तु इदानीम् अस्माभिः ज्ञातं यत् यत्र वयं जीवामः तस्य जगतः सृष्टिं स्थितिं संहारञ्च करोति यत् तत्त्वम् ईश्वरतत्त्वं तद्विषये सम्यक् ज्ञात्वा अस्माकं जीवनं चरितार्थं कर्तुम् अयमेकः अवसरः इति भागवतं तदर्थं भागवतद्वारा अस्माकं सार्थकता जीवनस्य तर्हि केचन वदन्ति ज्ञानं पर्याप्तं खलु पुनः भक्तिः किमर्थं तर्हि भक्ति संप्रदाये आदौ वैराग्यं वैराग्यतः ज्ञानं ज्ञानतः भक्तिः इति अतः भगवदितर विषयेषु विरक्तिर्भवति चेत् ज्ञानम् एकं भवति एक भगवत्तत्त्वम् अस्ति एतादृशम् एतादृशम् इति यदा ज्ञातं तत् तत्त्वं पुनः अन्यत्र मनो न गच्छति तत्रैव रमते अतः आत्मारामाश्च मुनयः निर्ग्रन्था अपि उरुक्रमे कुर्वन्ति अहैतुकीं भक्तिमिति किमर्थम् एतदर्थं यत् ज्ञानं शुष्कं मा भूत् शुष्कं ज्ञानं भवति चेत् शुष्कतामेव जनयति शोषयति अतएव गुलाबराव महाराजः वदन्ति ज्ञानेश्वरी वर्णन संदर्भे यत् ताता ने तया चे शुष्कत्व मात्र निवारिले इति महाराष्ट्र भाषया अर्थात ज्ञाने या शुष्कता आपादिता किंचिदिव आसीत् सा शुष्कता भागवत भक्ति संप्रदाय द्वारा परिहृता निवारिता अतः भागवत द्वारा किंचन माधुर्यं तत्र आनीतम् अतः कोटिशः जनाः अनन्तकालात् भागवत स्मरणेन चिन्तनेन रममाणाः एवं आनन्दमात्रम् अनुभवन्ति इति अतः यदि आनन्दः इति मोक्षस्य स्वरूपं तर्हि भक्ति द्वारा सः आनन्दः संप्राप्तव्यः इति एवं यथा वाल्मीकि महर्षेः शोकतः रामायणम् उद्भूतं तथा वेदव्यास महर्षेः शोकतः भागवतम् उद्भूतं यथा अर्जुनस्य विषादतः भगवद्गीतामृतं विसृतं विषादयोगतः तथा अत्र वेदव्यास महर्षेः शोककारणेन एतत् भागवतं भुवि संप्राप्तमिति वयं पश्यामः भागवतस्य आरंभे एतद् अस्माभिः ज्ञातव्यं यत् भागवतमिति काचन कथा इत्युक्ते कथा अत्र बहुविध कथाः भवन्ति 12 स्कन्धे पूर्वभागे उत्तरार्धे च श्रीकृष्ण कथाः सन्ति भागवत कथाः सन्ति इति परन्तु हयग्रीव विद्या गायत्री विद्या इति संप्रदायः अतः श्रीधरीय व्याख्यादिषु वयं पश्यामः भागवतमिति हयग्रीव विद्या इति अत्रैव गायत्री मंत्रस्य सारः दत्तः इति वयम् इतोपि पश्यामश्चेत् आरम्भतः
तत्र तत्र ब्रह्मसूत्राण्येव निक्षिप्तानि। ब्रह्मसूत्राणां सारः, यदा भगवद्गीता उपनिषदां सारः तथा भागवतं ब्रह्मसूत्राणां सारः। यदि ब्रह्मसूत्राणि भगवता बादरायणेन विरचितानि, बादरायणश्च भगवान् वेदव्यासः, यः पुराणवाङ्मयमपि सृष्टवान्, तर्हि एक एव इति मतम्। एक एव वेदव्यासः पुराणवाङ्मयं रचितवान्, ब्रह्मसूत्राणि कृतवान्, अनन्तरं महाभारतसंहितां च कृतवान् इति। अतः अत्र कथायां, श्रीकृष्णकथायां महाभारतकथायाः सन्दर्भाः भवन्ति। महाभारत विशिष्य अश्वमेधपर्वणि, सौप्तिकपर्वणि, मौसलपर्वणि ये प्रसंगाः सन्ति, तेषां प्रसंगानाम् अत्र संगतिर्भवति, सम्बन्धो भवति। अतः एवं विश्वसितुं शक्यते यत् महाभारतकर्ता यः वेदव्यासः, स एव अत्र श्रीमद्भागवत संहितामपि चकार इति विश्वसितुं शक्यते। यः कोऽपि वा भवतु, सः अस्माकं कृते परमादरणीयः, प्रातस्मरणीयः, हृदि धारणीयश्च सः वेदव्यासमहर्षिः। स एक एव जगद्गुरु पदम् अर्हति। जगद्गुरुः इत्युक्ते वेदव्यासः, तदनन्तरं शङ्कराचार्याः इति अस्माकं सम्प्रदायः। एतस्य भागवतस्य आरम्भे एव एवं खलु, जन्माद्यस्य यतोऽन्वयात् इतरतश्चार्धेष्वभिज्ञस्वराट् तेने ब्रह्म मुदाय आदिकवये मुह्यन्ति यत्सूरयः इति। पश्यन्तु, अत्र सत्यं परं धीमहि इति आगच्छति। अत्र मङ्गलश्लोके एवं स्मरणं कृतं भगवतः, तेन वस्तु किं, भागवतस्य विषयः कः इति तत्रैव दर्शितं। जन्माद्यस्य एकं ब्रह्मसूत्रं भवति, द्वितीयं सूत्रं जन्माद्यस्य यतः इति। तदत्र साक्षात् आगतं, तेनैव आरम्भः कृतः, यतः यस्मात् इति। जन्मादि अस्य, अस्य इति अनुभूयमानस्य, सर्वैः अनुभूयते यत् जगत्, तस्य जगतः यतः यस्मात्। तर्हि अस्य जगतः यस्मात् जन्म आदि, अर्थात् जन्म स्थिति संहाराः भवन्ति, तत् ब्रह्म इति ब्रह्मसूत्रे। तर्हि किं ब्रह्म इति संशये अथवा जिज्ञासायां तद् ब्रह्म इति निर्देशः। तर्हि कस्य निर्देशः कृतः, कीदृश ब्रह्मणः निर्देशः कृतः इत्युक्ते, यस्मात् जगतः सृष्टिर्भवति, स्थितिर्भवति, प्रलयश्च भवति, तत् ब्रह्म इति सृष्टिस्थिति संहाराणां कारणत्वेन ब्रह्म निर्देशः ब्रह्मसूत्रे कृतः। तदेव सूत्रम् अत्र स्वीकृतम्। एतत् ब्रह्म लक्षणम्। यदि ब्रह्म किम् इति कोऽपि पृच्छति, तर्हि कस्यापि लक्षणं देयम्। अग्निः कः इति पृच्छति चेत् वयं कथं लक्षणं दद्मः? उष्णस्पर्शवान् वह्निः इति खलु, उष्णस्पर्शवत् तेजः इति खलु वयम् उष्णस्पर्शः इति लक्षणं दद्मः। तर्हि ब्रह्मणः लक्षणं दातव्यं चेत् जगतः सृष्टिस्थिति संहार कारणं ब्रह्म इति लक्षणं। तर्हि केऽपि पृच्छन्ति, एतदेव लक्षणं? यदा सृष्टिर्नास्ति तर्हि ब्रह्म नास्ति किम्? तथा न भवति। पश्यतु, घटस्य निर्माणं मृत्तिकातः भवति। घटस्य निर्माणं, यत्र यत्र घटः तत्र तत्र मृत्तिका भवति। कोऽपि पृच्छति चेत् यत्र घटः नास्ति तत्र मृत्तिकापि नास्ति किम्? वयं वदामः तथा नास्ति, मृत्तिका तु अस्ति एव। मृत्तिका इत्येव सत्यं, छान्दोग्योपनिषदि वर्तते।
मृत्तिका इति भवत्येव खलु। घटः मृत्तिकातः भवति, अतः यत्र यत्र घटः तत्र तत्र मृत्तिका। यत्र घटः नास्ति तदापि मृत्तिका भवति। एवं जगतः सृष्टौ स्थितौ संहारे अनुस्यूत रूपेण ब्रह्म भवति। यत्र जगदिदं किंचन नास्ति तदापि ब्रह्म भवत्येव। अतः ब्रह्म सत्यम्। एतदेव अग्रे वस्तु शब्देन कथ्यते। वस्तु शिवदं तापत्रयोन्मूलनम् इत्यत्र वस्तु वसति इति वस्तु, वसति इति वासुः अपि, वासुश्च असौ देवश्च वासुदेवः श्रीकृष्णः। यः स्वयं सर्वदा भवति, स्वयं सर्वदा प्रकाशते, सः वासुदेवः, स एव श्रीकृष्णः। एवं वस्तु ब्रह्म। जन्माद्यस्य यतः तद् वस्तुतः भगवान्, तत् तत्त्वं, भगवत् तत्त्वं। किं तत्? जन्माद्यस्य यतः। तर्हि कोऽपि वदति एतद् अहं कथं जानीयाम्? यत् सम्पूर्णस्य जगतः सृष्टिः स्थितिः संहारः एकस्मात् तत्त्वात् भवति, तत् तत्त्वं भगवत् तत्त्वम् इति अहं कथं जानीयाम्? तर्हि प्रथमश्लोके यतो अन्वयात् इतरतश्च एतद्द्वयम् आगतम्। अन्वयात् इतरतश्च एतद् अस्माभिः कथं ज्ञातव्यम्? ईश्वर तत्त्वं भगवत् तत्त्वम् अन्वयात् ज्ञातव्यम्। अन्वयादेव, न व्यतिरेकतश्च इतरतश्च। तर्हि अन्वय व्यतिरेकाभ्याम्, अन्वयेन व्यतिरेकेण च, अन्वयेन व्यतिरेकेण च। अन्वयः अनु अयः, अन्वयः अनु अयः। अनु इति पश्चात्, पश्चात् इति कस्य पश्चात्? कार्यस्य पश्चात्। तर्हि अहं वदामि जगदेव एकं कार्यं, तर्हि जगति एतत् कार्यं किं, तत् कार्यं किं? प्रश्न एव व्यर्थः। जगदेकं कार्यम्, एतत् सम्यक् ज्ञातव्यं। जगत् एकं कार्यम्। अयम् अस्माकं वैदिक सम्प्रदायः। अन्येषां चार्वाकः वदेयुः, चार्वाकाः जगदिति एवं भवति चेत् स्वभावः इति। सांख्याः वदन्ति परिणामः, नैयायिकवैशेषिकादयः वदन्ति परमाणु कार्यमिति, वेदान्तिनः वदन्ति विशिष्य केवलाद्वैतिनः विवर्तः इति, काश्मीरशैवाः वदन्ति आभासः इति। आभासः जीवदृष्ट्या, स्वतन्त्रः इति ईश्वरदृष्ट्या। अस्तु, बहवः वादाः सन्ति, परन्तु एकं मनसि स्थापनीयं यत् वृक्षः जातः इति वयं जानीमः, जायते खलु। तत्र किञ्चन बीजं पतितं, बीजात् अंकुरः उत्पन्नः, अंकुरात् वृक्षः, तत्र किसलयानि, ततः पुष्पाणि पत्राणि सर्वं। तर्हि एकैकं पश्यामश्चेत् जगत् इति कार्यं, कार्यं सर्वं सकर्तृकम्। यदि कार्यं भवति, कर्तारं विना कार्यं कथं भवति? अतः कश्चन कर्ता भवति इति एक सामान्य तर्कः, एक सिंपल लॉजिक। यदि जगति किंचित कार्यमस्ति चेत् केनचित् कृतं, जगदेव कार्यं, तर्हि केनचित् कृतमिदं। परन्तु सः कः इति वयं कथं जानीमः? कुलालस्य पश्यतु, यदि घटः एकं कार्यमिति वयं जानीमः, घटस्य कारणरूपेण वयं मृत्तिकां जानीमः, कुलालः कुम्भार कुलालं जानीमः। परन्तु यदि जगदेव कार्यं, तस्य कारणरूपेण कः अस्ति इति वयं कथं जानीमः? प्रत्यक्षेण ज्ञातुं न शक्यते। वस्तुतः अनुमानेनापि परोक्षज्ञानमेव, साक्षात् ज्ञानं न भवति। यतः
अनुमान प्रमाणं सामान्य ज्ञानं ददाति, परन्तु विशेष ज्ञानं विशिष्ट ज्ञानं न ददाति। तर्हि विशिष्ट ज्ञानं स्पेसिफिक नॉलेज इति जगत् कारणस्य स्पेसिफिक नॉलेज कुतः? तर्हि वदति श्रुति प्रमाणेन तादृशी श्रुतिः भागवतम्। यतः भागवतमिति पुराणम्, अतः पुराणं न्यूनं वेदः उपरि इति बहवः चिन्तयन्ति, परन्तु भागवतमिति वेदः। किमर्थं? किमर्थं नाम यत्र साक्षात् भगवान् वर्ण्यते स एव वेदः। अतः भागवते आरंभे श्लोके किं वदति? सर्वत्र ईश्वर तत्वं भगवत् तत्वं अन्वयेन व्यतिरेकेण अस्माभिः ज्ञातव्यम्। तदेव यतोऽन्वयाद् इतरतश्च, अवगतं खलु? अन्वयात् इतरतश्च, यत्र यत्र घटः तत्र तत्र मृत्तिका, मृत्तिकां विना घटः नास्ति। अन्वयः व्यतिरेकः। यत्र यत्र घटः तत्र तत्र मृत्तिका, सत्यं। यत्र यत्र मृत्तिका न भवति तर्हि घटः कथं भवति? तर्हि मृत्तिका इति कारणरूपेण सत्यम्। अस्तु, तर्हि कोऽपि वदति तर्हि सांख्यानां प्रकृतिर्भवतु। किमर्थं तत्र भगवान् ब्रह्म इति? किमर्थं? तत्र समस्या तत्र श्लोके आगच्छति, जन्माद्यस्य यतोऽन्वयादितरतश्च अर्थेषु अभिज्ञः। सांख्यानां खण्डनम्। अर्थेषु अभिज्ञः, अर्थेषु तेषु तेषु अर्थेषु अभिज्ञः, अभिजानाति इति अभिज्ञः, ज्ञाता। एतेन किम्? ज्ञानवान्, संकल्पवान्, ईक्षणवान्, सः ईश्वरः, सः भगवान्। सांख्यानां प्रकृतिः जडा, अतः जड़ प्रकृतौ स्वसंकल्प सामर्थ्यं नास्ति। अतः भगवान् वेदव्यासः एकेन विशेषणेन तद् दर्शयति, यत् यत् जगतः सृष्टिस्थिति संहार कारणं तत् सांख्यानां प्रकृतिर्नास्ति। तद् अस्माभिः ज्ञातव्यम् अन्वयेन व्यतिरेकेण। अन्वय व्यतिरेकाभ्यां यत् स्यात् सर्वत्र सर्वदा इत्युक्तं खलु, तदेवं ज्ञातव्यम्। तदेव ईशावास्य उपनिषदः प्रथम मन्त्रे ईशावास्यम् इदं सर्वम्, इदं सर्वं यत्किंच जगत्यां जगत् जगद्रूपेण यत् भासते तत् ईशावास्यम्, ईश्वरेण आवास्यं वास्यं वस आच्छादने इति सर्वविध व्याख्यानं। तर्हि ईश्वर सत्ता एव सर्वत्र अस्ति, तद्विना जगतः स्वसत्ता नास्ति इति ज्ञातव्यम्। तर्हि कोऽपि जगत् कारणं प्रकृतिः इति वदति चेत् न, प्रकृतिः जडा, भगवत् तत्त्वमिति चैतन्यमेव। अतः तदैक्षत बहुस्यां प्रजायेय इति उपनिषद् वाक्येन एतदेव दर्शितं, यत् प्रथमं तत् भगवत् तत्त्वं संकल्पं कृत्वा तदनन्तरं सृष्टिं चकारे। अतः संकल्पं कः कर्तुं शक्नोति? यः चेतनः। जडपदार्थः संकल्पं न करोति। अतः भगवान् एव जगत् कारणम् इति अत्र अर्थेषु अभिज्ञः। तो कोऽपि वदेत्, अरे यदि चेतनः जगत् कारणं, जीवः चेतनः खलु, अतः जीवः जगत् कारणम् इति कोऽपि वदेत्। तदर्थं पुनः एक विशेषणं स्वराट्। स्वराट् इत्युक्ते स्वयं राजते इति स्वराट्, स्वप्रकाशः। वेदांत संप्रदाये स्वप्रकाशः कः? स्वप्रकाशं ब्रह्म, भगवान्, ईश्वरः। वस्तुतः जीवः इति ईश्वर एव, जीवो ब्रह्मैव। परन्तु ये केचन जीवं ब्रह्मणः पृथक् सत्ताकं मन्यन्ते, तत्र
जीवः जगत्कारणं जीवरूपेण न भवति इति दर्शयितुम् अत्र किं वदति? स्वराट्। अस्तु, यदि स्वराट् इति किंचित् जगत्कारणं तर्हि ब्रह्म भवतु। ब्रह्मा अर्थात् चतुर्मुखः। चतुर्मुख ब्रह्मा किमर्थं जगत्कारणं न इत्युक्ते वदति तेने ब्रह्म मुदा य आदिकवये मुह्यन्ति यत् सूरयः इति खलु। वदति तेने तेने इत्यत्र ततवान् विस्तारितवान् इति तनु विस्तारे धातोः परोक्ष लिट्। तेने ब्रह्म इति वेदं य आदिकवये कविर्मनीषी परिभू स्वयंभूः इति कविः ब्रह्म। ब्रह्मणे अर्थात चतुर्मुख ब्रह्मणे यः सृष्ट्यारंभे वेदं दत्तवान्। अतएव वदामः खलु हिरण्यगर्भः समवर्तताग्रे भूतस्य जातः पतिरेक आसीत् स दाधार पृथिवी। अस्मिन् मन्त्रे हिरण्यगर्भः समवर्तत इति वदति। अनन्तरं यो ब्रह्माणं विदधाति वेदांश्च प्रेह्णोति तस्मै इति वदति। अतः ब्रह्मणे यः वेदं दत्तवान्, अतः ब्रह्मापि जगत्कारणं न। य आदिकवये मुह्यन्ति यत् सूरयः। पंडितापि सम्यक् न जानन्ति एतद् विषये। पंडितापि न जानन्ति। किमर्थं? किमर्थम् इत्युक्ते पंडिताः यावत् जानन्ति तत्र परस्तात् ब्रह्म किञ्चिदिव जानन्ति। अतएव ज्ञानेश्वर्याम् उक्तं 13 यत् मणूनि यागश्रुति द्वैतभावे अद्वैती निरूपणाची वाहती वाटकेली इति वदति। अद्वैत सांगावे बोले द्वैत झाले तर्हि किमभवत्? वस्तुतः वेदः अद्वैतं वदामि इति उपक्रान्तः, परन्तु यदुक्तं तत्सर्वं द्वैतमेव जातम्। अतः पंडितापि तत्र मुह्यन्ति। तेजो वारि मृदां यथा विनिमयो यत्र त्रिसर्गो मृषा। तेज तेजः इति अग्निः, तेजः तेजस्तत्वं, वारि इति जलं, मृत् इति मृत्तिका, तेजो वारि मृदाम् एतेषां त्रयः। तेजो वारि मृदां यथा विनिमयो। अत्र श्रीधरीय व्याख्यायां भिन्नार्थः। यथा विनिमयः परस्परं विनिमयः इति। अतः एवमुच्यते जले तेजः किरणानां प्रतिबिंबनेन अथवा काचादिषु तेजः किरणानां प्रतिबिंबनेन पृथिव्याः उपरि तेजः किरणानां प्रतिबिंबनेन। एवं यत्र उदाहरणार्थम् एकत्र भूमिः तत्र तेजः किरणाः प्रतिफलन्ति, परन्तु तत्र वालुका वर्तते इति कारणेन तेजः किरणानां प्रतिबिंबनेन तत्र जलभ्रान्तिर्भवति। एवं तेजोवारि मृदां यथा विनिमयः परस्परं विनिमयः इति अनया रीत्या भ्रमः एवं भवति। यत् पृथिव्याः अंशः, तेजसः अंशः, जलस्य अंशः परस्परं यदा विनिमयं प्राप्नुवन्ति तदा भ्रमो भवति बहुधा। एवं उदाहरणेषु तत्र तत्र द्रष्टव्यं। यत्र त्रिसर्गो मृषा, त्रिसर्गः सर्गः सृष्टिः, मृषा क्वचित् अमृषा इत्यपि पाठः। मृषा इति मिथ्या, अमृषा इति सत्यं। श्रीधरीय संप्रदाये तावत् सृष्टिः सत्या, जगत् सत्यमेव। किमर्थं नाम सत्य ब्रह्मणः निष्पन्नमिति कारणेन जगदपि सत्यम् इति तेषां मतं। परन्तु शाङ्कर संप्रदाये जगत् मृषा मिथ्या। एवं यद आधारेण जगत् किंचित् कालपर्यन्तं भासते तद् ब्रह्म। पूर्वं किमुक्तं? जन्माद्यस्य यतः तद् ब्रह्म। तत् कथं ज्ञातव्यं?
अन्वय व्यतिरेकाभ्यां ज्ञातव्यं। तत् प्रकृतिर्नास्ति, यतः अर्थेषु अभिज्ञः अस्ति। जीवोऽपि नास्ति, यतः स्वराट् अस्ति। ब्रह्मापि नास्ति, यतः तत् कारणेन ब्रह्म ज्ञानं प्राप्नोति, वेदं प्राप्नोति। तादृशम् एकं तत् यत्र एतत् जगत् केवलं किञ्चित् समयपर्यन्तं भासते, तत् परमतत्त्वं भगवत्तत्त्वम् इति प्रथमश्लोके। अत्र एतत् द्रष्टव्यं यत् अस्माकं बहुधा भ्रमो भवति, परन्तु भ्रमः क्वचित् निरालम्बनः भवति, क्वचित् सालम्बनः भवति। यथा रज्जुं दृष्ट्वा सर्पं मन्यामहे, अत्र भ्रमो भवति। वस्तुतः कः पदार्थः? रज्जुः। कस्य ज्ञानं जातं? रज्जुज्ञानं न जातं, सर्प इति ज्ञानं जातं। तर्हि सर्पज्ञानस्य आलम्बनं किं? वस्तुतः रज्जुः। तथा जगत् इति ज्ञानस्य आलम्बनं किम्? एतत् जगत् इति ज्ञानं सर्पज्ञानवत्। अतः वदति एतस्य आलम्बनं ब्रह्म, तदेव ब्रह्म इति। धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि इति वदति। धाम्ना स्वेन, धाम इति तेजः स्थानं, स्वेन धाम्ना सदा निरस्तकुहकं, कुहकम् इति कपटं, कुहकं। तर्हि निरस्तकुहकम् इति ऋजु, सर्वदा ऋजु। तद् स्वप्रकाशेन सर्वदा ऋजु यदस्ति, यत्र कपटं, कापट्यं, वञ्चना, दम्भः नास्ति, तत् तत्त्वं। तत् कीदृशं? सत्यं परं, परं सत्यं। धीमहि, धीमहि इति वैदिकप्रयोगः। ध्यायेम, ध्यानं कुर्याम इति। अनया रीत्या एकं पेन्नाजी भवन म्यूट जाता है इति मन्ये। पेन्नाजी भवन म्यूट जाता है। प्रायः नेटवर्क समस्या अस्ति। पेन्ना महोदय म्यूट अस्ति, म्यूट जाता है इति दृश्यते। नारायणी भगिनी सन्देशं प्रेषयतु, अन्म्यूट् करोतु इति। ततः सः नास्ति अधुना। आगतवान् अस्ति, अधुना अस्ति। अस्तु, अहमस्मि। महोदय भवान् म्यूट जाता है इति बहुधा। इदानीं श्रूयते खलु? अधुना श्रूयते, अधुना श्रूयते, श्रूयते। तर्हि प्रथमदिने एतत् सर्वम् अज्ञात्वा यदि वयं भागवतकथां शृणुमः तर्हि कथा एव भवति। अतः यद् भगवत्तत्त्वम् अत्र प्रतिपादयितुम् इष्यते, यस्य ज्ञानं भवतु इति भगवान् वेदव्यासः संहितां कृतवान्, तद् भगवत्तत्त्वं प्रथमश्लोके सुष्ठु दर्शितम्। तत् कीदृशं? जन्माद्यस्य यतः सत्यं परं तद् वयं धीमहि, अर्थात् तस्य ध्यानं कुर्मः। अवगतम्? परन्तु किमर्थं द्वयं दत्तम् इत्युक्ते, जन्माद्यस्य यतः इति प्रथमपदैः तटस्थलक्षणम् उक्तम्, अर्थात् तत् स्वरूपं नास्ति। तर्हि ब्रह्मणः स्वरूपं किम् इत्युक्ते एतत् सत्यं परं, यत् सत् चित् आनन्दरूपं तद् ब्रह्म, तस्यैव सर्वदा
चिन्तनं स्मरणं मननम् अनुभवः करणीयः। एतत् सर्वं करणीयं, तदर्थं भागवतम् इति प्रथमश्लोकेन एतत् बोधितम्। इदानीं वस्तुतः प्रथमस्कन्धे एतस्य उपक्रमः दर्शयिष्यते, अर्थात् कथं एतस्य आरम्भः जातः इति दर्शयिष्यते। अत्र 29 अध्यायाः भवन्ति। पुनः द्वितीये तावत् न्यूनाः अध्यायाः, षष्ठे तावत् 6 अध्यायाः, द्वितीये 10 अध्यायाः भवन्ति। अत्र अधिक अध्यायास्तावत् दशमे कति 90 अध्यायाः। तर्हि वयम् एकस्य श्लोकस्य एतावन्तं कालं स्वीकृतवन्तः, तर्हि 18,000 श्लोकानां कृते 18,000 घण्टाः इति मा चिन्तयन्तु। वयं मुख्यतत्त्वानि स्वीकृत्य गमिष्यामः, यत् ग्राह्यं तद् अवश्यं गृह्णीमः इति। तर्हि एतत् प्रथमस्कन्धे शुकमहर्षेः आगमनपर्यन्तकथा भवति। तदनन्तरं पुनः शुकमहर्षि परीक्षित महाराजस्य द्वयोः संवादो भवति। अनेन क्रमेण कथा अग्रे गमिष्यति। एतद् वयं श्वः पश्यामः, यतः इदानीं पादोन 9 भवति। वस्तुतः अस्माकम् 8 आसीत्। अस्तु, अयं प्रथमदिवसः इति कारणेन किञ्चित् सर्वं सोढव्यं। श्वः प्रभृति 7 8 वयं सम्यक् कर्तुं शक्नुमः इति। इदानीं पुनश्च एकवारं भगवत् स्मरणं क्रियते। नारायणः परं ब्रह्म सर्वकारणकारणं प्रपद्ये वेङ्कटेशाख्यं तदेव कवचं मम। श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादशङ्करं लोकशङ्करम्। अस्मद्गुरुभ्यो नमः। हरिः ओम्। श्वः प्रभृति कथामपि वयं कुर्मः। तेन सह यद्यद् आवश्यकं तद् वयं स्वीकृत्य गच्छामः। परन्तु तत्त्वं न त्यक्तव्यं। तत्त्वम् अर्थात् दर्शनं भवति। दर्शनेन विना कथं जीवनम्? अतः आवश्यक सन्दर्भेषु वयं दर्शनमपि दृष्ट्वा कथां स्वीकृत्य कथायां दर्शनं किम् इति सर्वं योजयित्वा गच्छामः। एवम्। इदानीं पुनः किञ्चित् स्तोत्रादिकं भवति चेत् तत् कृत्वा वयं समापयामः।